सत्सङ्गदीक्षा स्वामिनारायण साक्षादक्षरपुरुषोत्तमः सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। देहोऽयं साधनं मुक्तेर्न भोगमात्रसाधनम् दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते। लौकिको व्यवहारस्तु देहनिर्वाहहेतुकः नैव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः। नाशाय सर्वदोषाणां ब्रह्मस्थितेरवाप्तये कर्तुं भगवतो भक्तिम् अस्य देहस्य लम्बनम्। सर्वमिदं हि सत्सङ्गात् लभ्यते निश्चितं जनैः अतः सदैव सत्सङ्गः करणीयो मुमुक्षुभिः। सत्सङ्गः स्थापितस्तस्मात् दिव्योऽयं परब्रह्मणा स्वामिनारायणेनेह साक्षादेवावतीर्य च। सत्सङ्गस्यास्य विज्ञानं मुमुक्षूणां भवेदिति शास्त्रं सत्सङ्गदीक्षेति शुभाशयाद् विरच्यते। सत्यस्य स्वात्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरोः सङ्गः सच्छास्त्राणां तथैव च। विज्ञातव्यमिदं सत्यं सत्सङ्गस्य हि लक्षणम् कुर्वन्नेवं विधं दिव्यं सत्सङ्गं स्यात् सुखी जनः। दीक्षेति दृढसङ्कल्पः सश्रद्धं निश्चयोचलः सम्यक् समर्पणं प्रीत्या निष्ठाव्रतं दृढाश्रयः। शास्त्रेऽस्मिन् ज्ञापिता स्पष्टम् आग्नोपासनपद्धतिः परमात्मा परब्रह्म सहजानन्ददर्शिता। सत्सङ्गाधिकृतः सर्वे सुखाधिकारिणः सर्वेर्हा ब्रह्मविद्यायां नार्यश्चैव नरास्तथा। नैव न्यूनाधिकत्वं स्यात् सत्सङ्गे लिङ्गभेदतः स्वस्वमर्यादया सर्वे भक्त्या मुक्तिं समाप्नुयुः। सर्ववर्णगता सर्वा नार्यः सर्वे नरास्तथा सत्सङ्गे ब्रह्मविद्यायां मोक्षे सदाधिकारिणः। न्यूनाधिकता कार्या वर्णाधारेण कर्हिचित् त्यक्त्वा स्ववर्णमानं च सेवाकार्यामिथ समैः। जात्या नैव महान् कोऽपि नैव न्यूनस्तथा यतः जात्या क्लेशो न कर्तव्यः सुखं सत्सङ्गमाचरेत्। सर्वेधिकारिणो मोक्षे गृहिणस्त्यागिनोऽपि च न न्यूनाधिकता तत्र सर्वे भक्ता यतः प्रभोः। स्वामिनारायणेनन्यदृढपरमभक्तये गृहीत्वाश्रयदीक्षाया मन्त्रं सत्सङ्गमाप्नुयात्। आश्रयदीक्षामन्त्रश्चैवं विधः धन्योऽस्मि पूर्णकामोऽस्मि निष्पापो निर्भयः सुखी अक्षरगुरुयोगेन स्वामिनारायणाश्रयात्। आश्रयेत् सहजानन्दं हरिं ब्रह्माक्षरं तथा गुणातीतं गुरुं प्रीत्या मुमुक्षुस्वर्ममुक्तये। काष्ठजां द्विगुणां मालां कण्ठे सदैव धारयेत्। सत्सङ्गं हि समाश्रित्य सत्सङ्गनियमांस्तथा गुरुं ब्रह्मस्वरूपं तु विना न सम्भवेत् भवेत्। तत्त्वतो ब्रह्मविद्यायाः साक्षात्कारो हि जीवने नोत्तमो निर्विकल्पश्च निश्चयः परमात्मनः। न स्वात्मब्रह्मभावोऽपि ब्रह्माक्षरं गुरुं विना नैवापि तत्त्वतो भक्तिः परमानन्दप्रापणम्। नापि त्रिविधतापानां नाशो ब्रह्म गुरुं विना अतः समाश्रयेत् नित्यं प्रत्यक्षमक्षरं गुरुं सर्वसिद्धिकरं दिव्यं परमात्मानुभावकम्। सर्वं दुर्व्यसनं त्याज्यं सर्वैः सत्सङ्गिभिः सदा अनेकरोगदुःखानां कारणं व्यसनं यतः। सुराभङ्गातमालादि यद्यद् भवेद् विमादकम् तद्भक्षयेत् पिबेन्नेव धूम्रपानमपि त्यजेत्। परित्याज्यं सदा द्यूतं सर्वैः सर्वप्रकारकम् त्यक्तव्यो व्यभिचारश्च नारीभिः पुरुषैस्तथा। मांसं मत्स्यं तथाण्डानि भक्षयेयुर्न कर्हिचित्
पलाण्डुं लशुनं हिङ्गो न च सत्सङ्गिनो जनाः पातव्यं गालितं पेयं जलं दुग्धादिकं तथा खाद्यं पानमशुद्धं यद्गृह्णीयाद्वस्तु तन्नहि शौर्यं न कर्हि चित्कार्यं सत्सङ्गमाश्रितैर्जनैः धर्मार्थमपि नो कार्यं चोरकार्यं तु कर्हि चित् नैवान्यस्वामिकं ग्राह्यं तदनुज्ञां विना स्वयं पुष्पफलाद्यपि वस्तु सूक्ष्मचौर्यं तदुच्यते मनुष्याणां पशूनां वा मद्गुणादेश्च पक्षिणां केषाञ्चिज्जीवजन्तूनां हिंसाकार्या न कर्हि चित् अहिंसा परमो धर्मो हिंसा त्वधर्मरूपिणी श्रुतिस्मृत्यादिशास्त्रेषु स्फुटमेवं प्रकीर्तितं यागार्थमप्यजादीनां निर्दोषाणां हि प्राणिनां हिंसनं नैव कर्तव्यं सत्सङ्गिभिः कदाचन यागादिके च कर्तव्ये सिद्धान्तं साम्प्रदायिकम् अनुसृत्य हि कर्तव्यं हिंसारहितमेव तत् मत्वापि यज्ञशेषं च वापि देव निवेदितं मांसं कदापि भक्ष्यं न सत्सङ्गमाश्रितैर्जनैः कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादि सूक्ष्महिंसापि नैव च सत्ता कीर्तिधनद्रव्य स्त्रीपुरुषादिकाप्तये मानेर्षा क्रोधतश्चापि हिंसां नैव समाचरेत् मनसा वचसा वापि कर्मणा हिंसने कृते तस्थितो दुःख्यते नूनं स्वामिनारायणो हरिः आत्मघातोऽपि हिंसेव न कार्योतः कदाचन पतनगलबन्धाद्यैर्विषभक्षादिभिस्तथा दुःखलज्जा भयक्रोधरोगाद्यापत्तिकारणात् धर्मार्थमपि कश्चिद्देहन्या न स्वं न वा परम् तीर्थेऽपि नैव कर्तव्य आत्मघातो मुमुक्षुभिः नैवापि मोक्षपुण्याप्ति भावात्कार्य सतत्र च भगवान् सर्वकर्तास्ति दयालु सर्वरक्षकः स एव नाशकः सर्वसङ्कटानां सदा मम भगवान् कुरुते यद्विहितार्थमेव तत्सदा प्रारब्धं मे तदिच्छेव स एव तारको मम नूनं शन्ति मे विघ्ना पापदोषाश्च दुर्गुणाः नूनं प्राप्स्याम्यहं शान्तिम् आनन्दं परमं सुखम् यतो मां मिलिता साक्षादक्षरपुरुषोत्तमः निश्चयेन तरिष्यामि दुःखजातं हि तद्बलात् विचार्येवं बलं रक्षेन्नाश्रितो निर्बलो भवेत् आनन्दितो भवेन्नित्यं भगवद्बलवैभवात् जीवनं बलमूत्रादि विसर्जनं स्थलेषु च शास्त्रलोकनिषिद्धेषु न कर्तव्यं कदाचन शुद्धिः सर्वविधा पार्या बाह्या चाभ्यन्तरा सदा शुद्धिः प्रियप्रसिद्धे च शुद्धिमति जने हरिः सत्सङ्गिभिः प्रबोद्धव्यं पूर्वं सूर्योदयात् सदा ततः स्नानादिकं कृत्वा धर्तव्यं शुद्धवस्त्रकम् पूर्वस्यामुत्तरस्यां वा दिशि कृत्वा मुखं ततः शुद्धासनोपविष्ट सन्निध्य पूजां समाचरेत् प्रभुपूजोपयुक्तेन चन्दनेनोर्ध्वपुण्ड्रकम् बाले हि तिलकं कुर्यात् कुङ्कुमेन च चन्द्रकम् उरसि हस्तयोश्चन्द्रं तिलकं चन्दनेन च स्वामिनारायणं मन्त्रं जपन् कुर्यात् गुरुं स्मरन् केवलं चन्द्रकः स्त्रीभिः कर्तव्यस्तिलकं नहि कुङ्कुमद्रव्यतो बाले स्मरन्तिभिर्हरिर्गुरुं ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः शरमहमित्येवं भक्त्या प्रसन्नचेतसा पुरुषोत्तमदासोऽस्मि मन्त्रमेतं वदेच्छुचिम् शरब्रह्मरूपत्वं स्वस्यात्मनि विभावयेत् कुर्याच्च मानसीं पूजां शान्त एकाग्रचेतसा हरिर्ब्रह्म गुरुश्चैव भवतो मोक्षदायको तयोरेव हि कर्तव्यं ध्यानं मानसपूजनम् स्थापयेत् चित्रमूर्तिश्च शुचिवस्त्रोपरिगतः दर्शनं स्याद्यथा सम्यक् तथा हि भक्तिभावतः मध्ये तु स्थापयेत् तत्र ह्यक्षरपुरुषोत्तमौ स्वामिनं हि गुणातीतं महाराजं च तत्परं प्रमुखस्वामिपर्यन्तं प्रत्येकगुरुमूर्तयः प्रस्थाप्य सेवितानां च प्रत्यक्षं मूर्तयः स्वयं
आह्वान श्लोकमुच्चार्य हरिं च गुरुमाह्वयेत् हस्तो बद्ध्वा नमस्कारान् कुर्याद्विदा स्वभावतः आह्वानमन्त्रश्चैवं विदः उत्तिष्ठ सहजानन्द श्रीहरे पुरुषोत्तम गुणातीताक्षर ब्रह्मन्नुत्तिष्ठ कृपया गुरो आगम्यतां हि पूजार्थम् आगम्यतां मदात्मतः सान्निध्यात् दर्शनात् दिव्यात् सौभाग्यं वर्धते मम मालामावर्तयेत् मन्त्रं स्वामिनारायणं जपन् महिम्ना दर्शनं कुर्वन् मूर्तीनां स्थिरचेतसा एकपादो स्थितो भूत्वा मालामावर्तयेत् ततः तपस ऊर्ध्वहस्तः सन् कुर्वाणो मूर्तिदर्शनम् ततः सञ्चिन्तयन् कुर्यादक्षरपुरुषोत्तमम् व्यापकं सर्वकेन्द्रं च प्रतिमानां प्रदक्षिणाः साष्टाङ्गदण्डवत्कार्या प्रणामः पुरुषैस्ततः नारीभिस्तूपविश्येव पञ्चाङ्गादा स्वभावतः प्रणामो दण्डवच्चैकक्षमायाचनपूर्वकम् भक्तद्रोहनिवारार्थं कार्योदिको हि प्रत्यहम् दिव्यभावेन भक्त्या च तदनु प्रार्थयेज्जपन् स्वामिनारायणं मन्त्रं शुभसङ्कल्पपूर्तये पूजयित्वेवम् अक्षरपुरुषोत्तमम् पुनरागममन्त्रेण प्रस्थापयन् निजात्मनि पुनरागमनमन्त्रश्चैवं विदः भक्त्येव दिव्यभावेन पूजा ते समनुष्ठिता गच्छाथ त्वं मदात्मानम् अक्षरपुरुषोत्तम ततः सत्सङ्गदार्ढ्याय शास्त्रं पठ्यं च प्रत्यहम् आदेशाशोपदेशाश्च यत्र सन्ति हरेर्गुरोः तदनु प्रणमेत् भक्तान् आदरानम्रभावतः एवं पूजां समाप्येव कुर्यात् स्वव्यवहारिकम् भोज्यं नैव न पेयं वा विना पूजां जलादिकम् प्रवासगमने चापि पूजां नैव परित्यजेत् वार्धक्येन च रोगादेरन्यापद्धेतु न तथा पूजार्थमसमर्थश्चेत् तदान्यैः कारयेत् सताम् स्वीय पूजा स्वतन्त्रा तु सर्वे रक्ष्या गृहे पृथक् जन्मनो दिवसादेव पूजाग्राह्या स्वसन्ततेः भक्ति प्रार्थना सत्संग हेतुना प्रतिवासरम् सुन्दरं मन्दिरं स्थाप्यं सर्वैः सत्सङ्गिभिः गृहे प्रस्थाप्यो विधिवत् तस्मिन्नक्षरपुरुषोत्तमो गुरवश्च गुणातीता भक्त्या परम्परागताः प्रातः प्रतिदिनं सायं सर्वैः सत्सङ्गिभिर्जनैः आरार्तिक्यं विधातव्यं सस्तुति गृहमन्दिरे उच्चेश्वरे जय स्वामी नारायणेति भक्तितः सतालिवादनं गेयं स्थिरेण चेतसा तदा ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा यैव रसवती पक्वा मन्दिरे तां निवेदयेत् उच्चार्य प्रार्थनं भक्त्या ततः प्रसादितं च मे हरये नर्प्यनग्राह्यम् अन्नफलजलादिकम् शुद्धोषं कीर्तमन्नादीनाद्यानेशे निवेदयेत् कीर्तनं वा जपं कुर्यात् स्मृत्यादि वा यथा रुचि गृहमन्दिरमास्ताय भावतः स्थिरचेतसा सम्भूय प्रत्यहङ्कार्या गृहसभा गृहस्थितैः कर्तव्यं भजनं गोष्ठी शास्त्रपाठादि तत्र च शुद्धोपासन भक्तिं हि पोषयितुं च रक्षितुं भक्तिं मन्दिर निर्माण रूपं प्रावर्तयद्धरिः ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा तथैवाज्ञापयामास सेवार्थं हरिणा सह तस्य चोत्तमभक्तस्य तस्यैवैवाक्षरस्य च ॐ स्वामिनारायणाय अक्षरपुरुषोत्तमाय स्वाहा वर्तत उत्तमो भक्तो ब्रह्म भगवतोऽक्षरम् नित्यं मायापरं नित्यं हरिसेवारतं यतः मन्दिराणां हि निर्माणं तदाज्ञामनुसृत्य च दिव्यानां क्रियते भक्त्या सर्वकल्याणहेतुना पुरुषोत्तममूर्त्या तन्मध्यखण्डे यथाविधि सहितं स्थाप्यते मूर्तिरक्षरस्यापि ब्रह्मणः एवमेव गृहाद्येषु कृतेषु मन्दिरेष्वपि मध्ये प्रस्थाप्यते नित्यं साक्षरः पुरुषोत्तमः प्रातः सायं यथा कालं सर्वसत्सङ्गिभिर्जनैः
निकटं मन्दिरं गम्यं भक्त्या दर्शाय प्रत्यहम् यथा स्वधर्मरक्षा स्यात् तथैव वस्त्रधारणम् सत्सङ्गे नरनारीभिः करणीयं हि सर्वदा सत्सङ्गदृढतार्थं हि सपार्थमन्तिके स्थितम् गन्तव्यं प्रति सप्ताहं मन्दिरं वापि मण्डलं पापि नारायण साक्षादक्षराधिपतिर्हरिः परमात्मा परब्रह्म भगवान् पुरुषोत्तमः स एकः परमोपास्य इष्टदेवो हि न सदा तस्यैव सर्वदा भक्तिः कर्तव्यानन्यभावतः साक्षात् ब्रह्माक्षरं स्वामी गुणातीतः सनातनं तस्य परम्पराद्यापि ब्रह्माक्षरस्य राजते गुणातीत समारब्ध परम्परा प्रतिष्ठितः प्रकटाक्षर ब्रह्मैक सम्प्रदायस्तिनो गुरुः एक एवेष्ट देवो न एक एव गुरुस्तथा एकश्चैवापि सिद्धान्त एवं न एकता सदा सिद्धान्तं सुविजानीयादक्षर पुरुषोत्तमं ब्रह्म विद्यात्मकं दिव्यं वैदिकं च सनातनं मुमुक्षूणां विमोक्षाय प्रकटो वर्तते सदा ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा ब्रह्माक्षर गुरुद्वारा भगवान् प्रकटः सदा सहित सकलेश्वर्ये परमानन्दमर्पयन् प्रीति कार्यात्मबुद्धिश्च ब्रह्माक्षरे गुरो दृढा प्रत्यक्ष भगवद्भावात् सेव्यो ध्येय स भक्तितः स्वामिनारायणो मन्त्रो दिव्यश्चालौकिकः शुभः जप्योऽयं सकलैर्भक्तिर्दत्तोऽयं हरिणा स्वयं क्षरं ब्रह्म विज्ञेयं मन्त्रे स्वामीति शब्दतः नारायणेति शब्देन तत्परः पुरुषोत्तमः स्वामिनारायणेनेह सिद्धान्तोऽयं प्रबोधितः गुरुभिश्च गुणातीतैर्दिगन्तेयं प्रवर्तितः ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा यज्ञपुरुषदासेन स्थापितो मूर्तिमत्तया गुरुचरित्रग्रन्थेषु पुनरयं दृढायितः ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा प्रमुख गुरुणा योऽयं स्वीयाक्षरे स्थिरीकृतः साक्षात् गुरोः प्रसंगेन लभ्यतेयं हि जीवने अयमेव स सिद्धान्तो मुक्तिप्रदः सनातनः उच्यते दर्शनं दिव्यम् अक्षर पुरुषोत्तमं सिद्धान्तं परमं दिव्यम् एतादृशं विचिन्तयन् सत्संगं निष्ठया क्रूर्यादानन्दोत्साहपूर्वकं निजात्मानं ब्रह्मरूपं देहत्रय विलक्षणं विभाव्योपासनं कार्यं सदैव परब्रह्मणः अक्षराधिपतिर्भक्तिं सधर्ममाचरेत् सदा धर्मेण रहितां नैव भक्तिं कुर्यात् कदाचन भक्तिं वाग्ज्ञानमालम्ब्य नैव धर्मं चरेत् जनः अपि पर्वविशेषं वालम्ब्य न धर्ममाचरेत् भङ्गासुरादिपानं वादिकादिक्रीडनं तथा गालिदानादिकं नैव परस्वपि समाचरेत् ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा परस्मात् ब्रह्मणोऽन्यस्मिन् अक्षरात् ब्रह्मणस्तथा प्रीत्यभावो हि वैराग्यम् अङ्गं भक्ते सहायकं निन्दा लज्जा भयापद्य सत्सङ्गं न परित्यजेत् स्वामिनारायणं देवं तद्भक्तिं कर्हिचित् गुरुम् ॐ स्वामिनारायणाय अक्षर पुरुषोत्तमाय स्वाहा वात्सल्यार्धात्मने नित्यम् आनन्द ब्रह्मयोगिने विश्ववन्द्य विनम्राय गुरवे प्रमुखाय च अञ्जलि शास्त्ररूपोऽयं सानन्दं भक्तिभावतः अर्प्यते प्रमुख स्वामी जन्मशताब्दि पर्वणि तनोतु सकले विश्वे परमानन्दमङ्गलम् स्वामिनारायण साक्षादक्षर पुरुषोत्तमः इति परब्रह्म स्वामिनारायण प्रबोधिता आग्नोपासन सिद्धान्त निरूपकम् प्रकट ब्रह्म स्वरूप श्री महंत स्वामी महाराजैः स्वहस्ताक्षरे गुर्जर भाषया लिखितम् श्री स्वामिनारायण भगवाननी